కనకదార స్తోత్రం ధ్యానం వందే వందారు మందారమిరానందకందలం అమందానందోహబంధురం సింధూరానం అంగం హరే పులకభూషణమాశ్రయంతి బృంగాంగనేవ ముకులాభరణం తమాలం అంగీకృతిల విభూతిర పాంగలీ మాంగల్యదాస్ మమదేవత मुहुर्विदति वदने मुरारहे प्रेमत्रापाप्रणि हितानि गतागतानि माला दृश्योर्मधुकरीवा महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपी ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दिवरोदरसहोदरमिन्दिरायः आ आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्ति तकनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाह्वान्तरे मधुजितः हा। श्रितकौस्तुभेया हारावली वा हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः कालाम्बुदालीलितोरसिकैटबारेः धारादरे स्फुरति यात्तटिदङ्गने वा मातुः समस्तजगतां महनीया मूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यबाजि मन्मथेन मया पतेतदिह मन्तरमीक्षणार्धं मन्दालसं च मकरालयकन्यकायः दद्यादयानुपवनो द्रविणाम्बुदारम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीयचिराय दूरम् नारायणप्रणयिनी ना नयनाम्बुवाह ना इष्टाविशिष्टमतयोऽपि यया दयार्द दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदर दीप्तिरिष्टां पुष्टिं कृशीष्टमम पुष्करविष्टरायः गीर्देवतेति गरुडध्वज सुन्दरीति शाखम्बरीति शशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै ರತ್ನೈ ನಮೋಸ್ತು ರಮಣೀಯ ಗುಣಾರ್ಣವಾ ಶೈ ನಮೋಸ್ತು ಶತಪತ್ರಕೇತನಾಮೋಸ್ತು ಪುರುಷೋತ್ತಮವಲ್ಯ ನಮಸ್ತು ನಾಲೀಕನಿಬಾನು ದೂಧೋದ್ಧ ಜನ್ಮಭೂಮ್ಯೈ ನಮೋಸ್ತು ಸೋಮೃತಸೋದರೈ ನಮೋಸ್ತು ನಾರಾಯಣವಲ್ಲ सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानस्ये त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमालिशोभे भगवति हरिवल्लभे मनोग्ने प्रसीदमह्यम् दिग्गस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलाचारुजलप्लुताङ्गीं प्रार्थन मामि जगतां जननीमशेषलोकादिनाथगृहिणी ममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम प्रथमं पात्रमकृत्रिमं दयायः स्तुवन्ति ये स्तुतिभिरमुरन्महं त्रयीमयीं त्रिभुवनमातरं भ्रमां गुणादिका गुरुतराभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयः ಪಾಠಾಂತರದ ಶ್ಲೋಕಗಳು ನಮೋಸ್ತು ಹೇಮಾಂಬುಜಪೀಟಿ ಕಾ ನಮೋಸ್ತು ಭೂಮಂಡಲ ನಾಯಿಕಾ ನಮೋಸ್ತು ದೇವಾದಿ ದಯಾಪರಾಯೈ ನಮೋಸ್ತು ಶಾಂಗ್ನಾುಧವಲ್ಲಭಾಯ ನಮೋಸ್ತು ದೇವ್ಯೈ ಭೃಗುನಂದನಾೈ ನಮೋಸ್ತು ವಿಷ್ಣುರು ನಮೋಸ್ತು ಸ್ಥಿರೈ ನಮಸ್ತು ಲಕ್ಷ್ಮೈ दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै का नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै देवी प्रसीदजगदीश्वरि लोकमातः कल्याणगात्रिकमलेक्षणजीवनाथे दारिद्र्यभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः फलश्रुतिसुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितं त्रिसंयम्यप्पटे नित्यं सा कुबेरसमो भवेत् इति श्रीमशङ्कराचार्यकृत श्रीकनकधारास्तोत्रं सम्पूर्णम्